राजधानी। कर्णाटकसिंहासनप्रतिष्ठापनाचार्या श्रीमद्राजाधिराजगुरु भूमण्डलाचार्या ऋष्यशृङ्गपुरवराजेश्वरा तुङ्गभद्राजेरवासी श्रीमद्विद्याशङ्करपादपद्माराजका श्रीमज्जगद्गुरु श्रीमदभिनवविद्यातीर्थ महास्वामि गुरुकरकमलसञ्जाता श्रीमज्जगद्गुरु श्रीभारतीतीर्थ महास्वामिनां तत्करकमलसञ्जाता श्रीमज्जगद्गुरु श्रीविधुशेखरभारती महास्वामिनां च चरणारविन्दयोः साष्टाङ्गप्रणामान् समर्पयामः।